ఈ కెమెరాలకి అమ్మ ఓకే థాంక్యూ अच्युताय नमः ओम अनंताय नमः ओम गोविंदाय नमः ओम अच्युताय नमः ओम अनंताय नमः ओम गोविंदाय नमः ओम केशवाय नमः ओम नारायणाय नमः ओम माधवाय नमः ओम गोविंदाय नमः ओम विष्णुवे नमः ओम मधुसूदनाय नमः ओम विक्रमाय नमः ओम वामनाय नमः ओम श्रीधराय नमः ओम ऋषिकेशाय नमः ओम उत्तरापाय नमः ओम दामोदराय नमः उत्तिष्ठन्तो भूतग्रहाः एते भूमिपालकाः एते सामविरोधेन ब्रह्मगर्भ समारभे शुक्लां वरदरं विष्णुं चतुर्वर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये ओम देवे कल्पनाथवे गोमकरन्दर ब्रह्मवारं सदाश्यंजोरयासरे शुभ नक्षत्रे रेवती नक्षत्रयुक्तायाम शुभातीत एवं नागगोत्रोद्भवस्य अनुराधा नक्षत्रे उष्टिकराजो जाताया नीलिमा गुणा नामधेयाया सकुटुम्बानां च क्षेमाय आरोग्य ऐश्वर्याणाम् अभिवृद्धिर्थम् एवं नागगोत्रोद्भवस्य दृष्टा नक्षत्रे कुम्भराशौ जातस्य गुणशेखर नामधेयस्य अनुरूपत्या नीलाधा नक्षत्रे उष्टिकराजो जाताया नागराणी नामधेयाया सकुटुम्बानां च क्षेमाय आरोग्य ऐश्वर्याणाम् अभिवृद्धिर्थम् नूतन चलनचित्र प्रारंभोत्सव समये महागणाधिपति ओम गणाना गणपति गुंभवामहे रविंगवीराम वरसहस्तवम जयस्वराणं ब्रह्मणां ब्रह्मस्पदान श्रवणं नोदविसीदनादरम् महागणाधिपतिम् आवाहयामि स्थापयामि पूजयामि रत्नसिंहासनं समर्पयामि श्रीमन् महागणाधिपतये नमः आवाहयामि आवाहयामि रत्नसिंहासनं समर्पयामि श्रीमन् महागणाधिपतये नमः
हस्तयोः अर्घ्यं समर्पयामि पादयोः पाद्यं समर्पयामि मुखे आदरणीयं समर्पयामि समर्पयामि भजोपवस्थानमो चेतधातरा योगश्रतमो रहस्य पादय देह उपचलीरपदातरः दशसादन्नमामौल्यस्य क्षयोर्जन्मधा आपो जनयधा जनः ओम सुमुखाय नमः ओम एकदन्ताय नमः ओम कपिलाय नमः ओम गजकर्णिकाय नमः ओम लंबोदराय नमः ओम धूमकेतवे नमः ओम धराध्यक्षाय नमः ओम भालचन्द्राय नमः ओम गजाननाय नमः ओम मकरन्दाय नमः ओम शूर्पकर्णाय नमः ओम हेरम्बाय नमः ओम स्कन्दपूर्वजाय नमः ओम श्रीवत्सचतुरप्रदाय नमः श्रीमन्महागणाधिपतये नमः नारायणविधपरिमळपत्रपुष्पाणि समर्पयामि सुपरिमल धूपम समर्पयामि धूर्वसि धूर्वधूपम संदर्शयामि धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि भगवन्तं पुण्डरीकाक्षमावाहयामि स्थापयामि पूरयामि पादयोः अर्घ्यं समर्पयामि पादयोः पाद्यं समर्पयामि मुखे आगमनीयं समर्पयामि भूमिं ओमाधवाय नमः ओम गोविंदाय नमः त्वमिष्टमे ओम अच्युताय नमः ओम नाथवाय नमः ओम इन्द्राय नमः ओम हरये नमः ओम श्रीकृष्णाय नमः ग्रापयामि धूर्वसि धूर्वधूपं साक्षात् प्रत्यक्ष दीपं सन्दर्शयामि दीपानन्तरं शुद्धागमनीयं समर्पयामि महालक्ष्मीमावाहयामि स्थापयामि पूजयामि स्थापयामि सन्निधापयामि अभिकरोमि कर्माणि पश्यतो व्रतानि पश्येन्द्रस्य यज्जस्सखाष्टो परमं परमं सारसिन्धुरक्षणा आवाहयामि स्थापयामि पूजयामि स्थापयामि अभिमेनरोमिरात्रिसमं स्थानं ब्रह्माण्डे रात्रिं च न वेङ्कटेश समो देवो भूतो भविष्यति ॐ प्रणो देवी आचनस्
सरस्वती आवाहयामि स्थापयामि पूजयामि सन्निधापयामि अभिमुखे करोमि महासरस्वती आवाहयामि स्थापयामि पूजयामि सन्निधापयामि वसुदं देवं तं सजानुरवर्धयो देवमेव नारन्द्रं पृष्टं वन्दे जगद्गुरो पुष्पसंकाशंहारनूपुरशोभितं रत्नकङ्कणगेयोरङ्कृष्टं वन्दे जगद्गुरो ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुप्रचोदयात् श्री वेणुगोपालस्वामिने समर्पयामि धूपमाग्रापयामि ओम दशांगं गुग्गलोपेतं सुगंधं सुमनोहरं आश्रयस्थलो देवानां धूपोऽयं प्रतिरुक्षणाम् सर्वाणि रूपाणि विजित्य धीरः नानानि कृत्वास्ते तमेवं विद्वान् अमृत इह भवति नान्यः पन्थायनाय विद्यते यज्ञेन यज्ञमैनन्त देवाः तानि धर्माणि प्रथमान्यासन् देहानं महिमान सुनन्ते यत्र पूर्वे साध्याः सन्ति देवाः अद्य सम्बोध प्रदेशेन सह विश्वकर्मणः समवर्तते तस्य तस्याविदधद्रूपवेदि तत्पुरुषस्य विश्वमाजानमग्रे वेदामेनं मृढं महान्तम् आदित्यवर्णं तवः परस्ताद् तमेवं विद्वान् अमृत इह भवति नान्यपन्थामित्यधेयनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते
तस्य धीरा परिजानन्ति योनिम् मरीचीरा पदमिच्छन्ति वेदसः यो देवेभ्य आदमने यो देवानः ब्रह्मणः पूर्वो यो देवेभ्यो जातः नमः रुचाय ब्राह्मये रुचम् ब्राह्मम् जनयन्तः देवा अग्रे जल प्रवन्न यस्वैवम् ब्राह्मणो विद्यात् तस्य देवा सन्तशे यदुत्तरगम् सदस्थम् विचक्रमाण स्त्रेदोर्गायो विष्णोरनाटमसि विष्णो मृतमसि विष्णो स्तत्रेस्त विष्णो सुक्रमस्य सैवन्द विद्धा विष्णो पदे परमे मध्वमुत्सः प्रदत् विष्णुष्टपते वीर्याय विगोर भीमः कुचरोगिरिष्ठाः यस्योरुषु त्रिषु विक्रमणेषु अधिक्षियन्ति भुवनानि विश्वाः परोमात्रया तनुभावृथाना न ते महित्वमन्नस्तुवन्ते उभे ते वित्तरजसे पृथिव्या विष्णो देवत्वम्
दिव्य मंत्र पुष्पाञ्जलिं समर्पयामि विचक्रमे पृथ्वी मेष एतान् क्षेत्राय विश्वर्मरसे ददस्यन्ने साम्राज्यं भोजं स्वाराज्यं वैराज्यं पारमेश्वराज्यं महाराज्यमाधिपत्यमयं समन्तवैयाश सर्वभूमः सर्वायुषः अहं धातो भिगेनो मरुतः परिवेकारो मरुतस्य सङ्गृहीत् आयुष्यस्य नाम जानिकानि च पापानि जन्म दिव्य मंत्र पुष्पाञ्जलिं समर्पयामि अष्टदाय गोदाय महादरे सर्वगामार्थसिद्धये शोभनार्थे क्षेमाय पुनरागमनाय च प्रोड्यूसर गारु वच्चि डैरेक्टर गारु अंदर सार सर कुंचम सर फ्रेंड्स सर कुंचम स्किनर हैंड दिस सर हम मेरे ओके मैं आया मनुष्य मार कौर हम राइट बोल कर रहे हैं सर कितना मैं मुड़ा అందుకనే దిల్రాజు ప్రొడక్షన్స్ అండ్ Munad Team Works, Shakuntala, their biggest hit going to come in near future. Camera. Okay, looks as spread here, right? Okay, okay. Spread here. Okay, fast me. Down here, camera down. అశోక్ గారు మణి గారు మణి గారు నీలిమా ఓకే గ్రూప్ ఫోటో కూడా ఇక్కడ పెడతారా ఓకే రెడీ
300 ఫోటోస్ తీశారు కదా ఇది ఆల్రెడీ మెన్ ఓల్డర్ పీపుల్ జనరల్ ఇట్స్ రికమెండెడ్ కోవాక్స్ టేక్ వన్ ఫోటో ఐ యామ్ ది ఈక్వల్ మీ ఇన్ బిట్వీన్ దిస్ ఇస్ షేర్ సమ్ ఆఫ్ మై ఎక్స్పీరియన్స్ ఆల్రెడీ ఇన్ We'll catch up first of some time. Often we will come on. Often we will question this, sir. Okay. Okay. Who is this? You are on. This camera will come on. Okay. Thank you.